नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्य महामते। महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। श्रीगार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन्योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय नै भुक्तिमुक्तिप्रदं जप्यमनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आस्तिक्यसिद्धये नृणां क्षिप्रधर्मार्थसाधनम्। आद्यन्ति मानवाः सर्वे धनाभावेन केवलं सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी। सर्वेषां सारभूतैका विद्यानां केन कीर्तिता प्रत्यक्षसिद्धिदा ब्रह्मन् तामच्चक्ष्वदयानिधे। सनत्कुमार उवाच। साधुपृष्टं महाभागा सर्वलोकहितैषिणी महातामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्मविष्णुमहादेव महेन्द्रादिमहात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः किं पुनस्तज्जपाज्ञापि सर्वेष्टार्थानवाप्नुयात्। अस्य श्रीलक्ष्मीदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकरमचिक्लीतेन्दिरासुतादयो महात्मानो महर्षयः। अनुष्ठुप्छन्दः। विष्णुमायाशक्तिमहालक्ष्मीः परा देवता। श्रीमहालक्ष्मीप्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः। क्रौमित्यादिषडङ्गन्यासः। ध्यानम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम्। पूर्णेन्दुबिम्बवदनां रत्नाभरणभूषितां वरदाभयहस्ताभ्यं ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिसं ध्यायेत् सुखसिद्धिस्वरूपिणी। हरिः ओम्। नित्यागतानन्तनित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमा शक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययिनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रिः कालरात्रिस्त्रिलोचनी भद्रकाली कराली च महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मीर्मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिखा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमा देवी ब्रह्मविद्याप्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा। कालिका पञ्चिका वाग्मी हविः प्रत्यधिदेवता। देवमाता सुरेशान वेदगर्भाम्बिका धृतिः। सङ्ख्या जातिः क्रियाशक्तिः प्रकृतिर्मोहिनी मही। यज्ञविद्या महाविद्या गुह्यविद्या विभावरी। ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा। दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी। सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी। गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका। शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता। सेव्या दुर्गा कुबेराक्षी करवीरनिवासिनी। जया च विजया चैव जयन्ती चापराजिता। कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी। सर्वज्ञशक्तिः श्रीशक्तिर्ब्रह्म विष्णुशिवात्मिका। इडा पिङ्गलिका मध्या मृणाली तन्तुरूपिणी। यज्ञेशानी प्रधा दीक्षा दक्षिणा सर्वमोहिनी। अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा। सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी। वेदशास्त्रप्रदा देवी षडङ्गादिपदक्रमा। शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। प्रतिनिमेनका देवी ब्रह्माणी ब्रह्मचारिणी। एकाक्षरपरा तारा भवबन्धविनाशिनी। विश्वम्भराधराधारा निराधाराधिकस्वरा। राका कुहूरमावास्या पूर्णिमानुमतिद्युतिः। सिनीवाली शिवावस्या वैश्यदेवीपि सङ्गिला। पिप्पला च विशालाक्षी रक्षोघ्नी वृष्टिकारिणी। दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी। शारदा शिरसन्धाना सर्वशास्त्रस्वरूपिणी। युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी। अयुद्धा युद्धरूपा च शान्ता शान्तिस्वरूपिणी। गङ्गा सरस्वती वेणी यमुना नर्मदा पगा। समुद्रवसनावासा ब्रह्माण्डश्रेणिमेखला। पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा। रक्ता कृष्णा सिता पीता सर्वा वर्णा निरीश्वरी। कालिका चक्रिका देवी सत्या तु वटुका स्थिता। तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरे। विश्वम्भरधरा कर्त्री गणार्गणविभञ्जनी। सन्ध्या रात्रिर्दिवा ज्योत्स्ना कला काष्ठानिमेषिका। उर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी। कपिला कीलिका शोका मल्लिका नवमल्लिका। देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका। कौशिकी वैदिकी देवी सौरी रूपाधिकातिभा। दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा। श्री सौम्यलक्ष्मणातीत दुर्गा सूत्रप्रबोधिका। श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्तिरेव च। श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टर्मनीषिणी। विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी। महेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी। अवस्थात्रयनिर्मुक्ता गुणत्रयविवर्जिता। ईषणत्रयविर्मुक्ता सर्वरोगविवर्जिता। योगिध्यानान्तगम्या च योगध्यानपरायणा। त्रयी शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मावती कृतिः। गौतमी गोमती गौरी ईशानहंसवाहनी। नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा। चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा। स्तम्भनी क्षोभिणी मारी ब्राह्मिणी शत्रुमारिणी। मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी। रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी। सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका। दशवायुजयाकारा कला षोडशसंयुता। काश्यपी कमला देवी नादचक्रनिवासिनी। मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी। अविद्या शार्वरी भुञ्जा जम्भासुरनिबर्हिणी। श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी। आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा। श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी। मृतसञ्जीविनी मैत्री कामिनी कामवर्जिता। निर्वाणमार्गदा देवी हंसिनी कालिका क्षमा। सपर्या गुणिनी भिन्ना निर्गुणा खण्डितशुभा। स्वामिनी वेदिनी शक्या शाम्बरी चक्रधारिणी। दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः। चिन्तामणिश्चिदानन्दा पञ्चबाणप्रबोधिनी। बाणश्रेणी सहस्राक्षी सहस्रभुजपादुका। सन्ध्याबलिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा। वासवी वारुणी सेना कुलीका मन्त्ररञ्जनी। जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा। मन्त्रब्रह्मणविद्यार्था नादरूपा हविष्मती। अधर्वणी श्रुतिः शून्या कल्पना वर्जिता नती। सत्ता जातिः प्रमामेया प्रमितिः प्राणदा गतिः। अपर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी। त्रैलोक्यमोहिनी विद्या सर्वभर्तृक्षराक्षरा। हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता। सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता। वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता। चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी। कोकिलाकुलचक्रेशा पक्षतिः पङ्क्तिपावनी। सर्वसिद्धान्तमार्गस्था षड्वर्णा वरवर्जिता। शतरुद्रहरा हन्त्री सर्वसंहारकारिणी। पुरुषा पौरुषी तुष्टिः सर्वत्र प्रसूतिका। अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी। भार्गवी याजुषी विद्या सर्वोपनिषदा स्थिता। व्योमकेशाखिलप्राणा पञ्चकोशा विलक्षणा। पञ्चकोशात्मिका प्रत्यक्रुञ्च ब्रह्मात्मिका शिवा। जगज्जराजनित्री च पञ्चकर्मप्रसूतिका। वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः। अष्टादशचतुष्षष्टिपीठिका विद्ययायुता। कालिकाकर्षणश्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोका वाराही धरणी ध्रुवा। नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्बला स्थिरा लक्ष्मीर्जरा मरणनाशिनी। श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिर्देवमाता च अष्टपुत्राष्टयोगिनी। अष्टप्रकृतिरष्टाष्टविभ्राजद्विकृताकृतिः। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी। ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्बरी महासोणा गरुडोपरि संस्थिता। सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक्षकारान्ता सर्वविद्याधिदेवता। मन्त्रव्याख्याननिपुणा ज्योतिश्शास्त्रैकलोचनी। इडा पिङ्गलिका मध्यः सुषुम्ना ग्रन्थिभेदिनी। कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका।